अग्नेस्तानो दासिवाजो विसर्जनन्दे वावीताये तुआ गृहनामि बृहद्ग्रावा शिवानस्पतियाः स एदन्दे रेड्यो हाभिः सुसामीक्वा सुसामी सामीक्वा हाविक्रेदेहि कारिखिरासी सामदर्शयतु वा क्षितिया उन्नयामि समापो अद्वीरगमाता समो खदिवीरो खदिः द्वादेशो गणासो उपरामियाः पदय तेजपाः गृहस्याधारा अर्घो नपाजी काष्ठा वृन्दन्नोर्मिभिः बिन्वमानः अहिरिवा भोगैः व्रजेति वा हुञ्जायाहेतिं हरिवादमानः हस्तग्नो विश्वा वायुना निर्विद्वान् पुमान् पुमारुन्धं परिवा पुष्पता द्रव्याणि समर्पयामि काण्डात् काण्डात् द्रवो हन्ति परुकः परुकस्वरि एवानो पूर्वे प्रदनुनासहेन हृदयेन च मन्दारमालाङ्कुलितालकाये कपालमालाङ्कितशेखराय दिगम्बराय च दिगम्बराय नमः शिवाय च नमः शिवाय शिवो भावप्रजाभ्यो मानुके विश्वमङ्गिराः माद्या वा पृथिवी अविशो चिर्मक्षं मा वनस्पतीना ग्रापयामि प्रत्यक्षदीपं सन्दर्शयामि हस्तौ प्रक्षाल्य दिलीप्राणां लेपाना समानानाविमण्डले उदानकण्ठदेशस्याध्यानां सत्त्वदीर्घः प्राण